अधिकार परिग्रह बद्धति अधिष्ठे पादुका सामे यस्यात् सकेतवासिभिः अन्वयव्यतिरेकाभ्याम् अन्वमीयत वैभवम् अधिष्ठे पादुका सामे यस्यात् सकेतवासिभिः अन्वयव्यतिरेकाभ्याम् अन्वमीयत वैभवम् मोचितस्थिरचरान् अयत्नतः कोशलान् जनपदान् उपास्महे येषु कांश्चन बभूव वत्सरान् दैवतं धनुज वैपादुका साम्राज्यसम्पदिव दास जनोचितात्वं रामेण सत्यवचसा भरताय दत्ता सत्त्वां निवेश्य चरणावनि भद्रपीडे पृथ्वी भुभोज भुभुजे च यशो विभूति भोगान् अनन्यमनसा मणिपादुके त्वं पुष्णासि हन्त भजताम् अनुषङ्गसिद्धान् तेनैव नूनम् अभवत् भरतस्य साधोः अप्रार्थितं तदिह राज्यम् अवर्जनीयम् रामप्रयाणजनितं व्यपनीयशोकं रत्नासने स्थितवती मणिपादरक्षे पृथ्वीं निजेन यशसा विहितोत्तरीयाम् एकाद मत्पत्रतिरकां भवति विदेने रामाज्ञया परवती परिगृह्य राज्यं रत्नासनं रघुकुलोचितम् आश्रयन्ति शुद्धां पदावनि पुनर्भवति विदेने स्वातन्त्र्यलेशकलुषां भरतस्य कीर्तिम् पौलस्य वीरवदनस्तभकावसानात् पुष्पाणि दण्डकवने अवचेतुम् इच्छो रक्षादुरं धृतवती मणिपादुके त्वम् रामस्य मैथिलसुधासहिते प्रचारे पादावनि प्रचलचामरभृन्दमध्ये भद्रासनस्तरगता भवति विरेजे आकीर्णदिव्यसलिले कटके सुमेरोः अम्भोजिनीव कलहायित हंसयूदा मान्ये रघुद्वगपदे मणिपादुके त्वां विन्यस्य विग्रहवतीम् इव राज्यलक्ष्मी आलोलम् अक्षवलयी भरतो जटावान् आलम्प्य चामरम् अनन्यमनास्ति सेवे प्राप्ते दिवं दशरते भरते विलक्षे पर्याकुलेषु वृषम् उत्तरकोशलेषु त्वं चेत् उपेक्षितवती कैवा भविष्यत् गोपायितुं गुहसकस्य विभो पदं तत् भ्रातुर्यदम्बविरहाद् भरते विषण्णे दाक्षिण्यम् आश्रितवती मणिपादुके त्वम् आसीत् अशेष जगतां श्रवणामृतं तत् वाचालगाहलसखं विरुतं तदा ते राज्यं ददा दशरथात् अनुरामतः प्राक्
बिभ्राणय शरणरक्षिणि वीतकेतम् तुल्याधिकार भजनेन बभूव धन्यो वंशस्त्वयाम्ब मनुवंश महीपतीनाम्। वर्षाणि तानि वृषलो न तपांसि तेपे भालो न कश्चित् अपि मृत्युवशं जगाम। राज्ये तवाम्ब रघुपुङ्गव पादरक्षे नैवापरं प्रतिविधेयम् अभूत् प्रसक्तम्। विश्वं त्वदाश्रित पदाम्बुज सम्भवायां यस्यां प्रतिष्ठितमितं मणिपादरक्षे। आसीत् अनन्यशरणा समये यतावते सापि त्वया वसुमती विहित प्रतिष्ठा। प्रायेण राम विरह व्यथिता तदानीम् उत्सङ्गम् आश्रितवती तव राज्यलक्ष्मी। तामेव देवि ननु जीवयितुं जलार्द्राम् अङ्गीचकार भवती भरतोपनीताम्। वीरव्रत प्रणयिनी प्रथमे रघूणाम् प्राप्ते चिराय भरते व्रतपाशितारम्। यत्त्वा पदावनितता विविधान् विहारान् एकासिका व्रतम् अपूर्वम् अवर्तयत्वम्। काकुस्तपादविरह प्रतिभन्नमौनाम् निष्पन्दताम् उपगताम् मणिपादरक्षे। आश्वासयन् इव मुहुर्भरतस्तदानीम् सीतैरवीजयत चामरमारुतैस्त्वाम्। यत्र क्वचित् विहरतोऽपि पदारविन्दम् रक्ष्यं मया रघुपतेरिति भावयन्त्या। निस्तेषमेव सहसा मणिपादरक्षे निष्कण्डकं जगतितं वितते भवत्या। रामं त्वया विरहितं भरतं च तेन त्रातुं पदावनितदा यतभूत् प्रतीतम्। रामानुजस्य तव चाम्ब जगत्समस्तम् जागर्ति तेन खलु जाकरणव्रतेन। अन्तःपुरे परिजनै समयोपयादैः अभ्यर्चिता भवसि या विनयोपपन्नैः। सा कोशलेश्वरपदावनि भूपतीनाम् सङ्घट्टनं मकुटपङ्क्तिभिरन्वभूस्त्वम्। प्राप्याधिकारम् उचितं भुवनस्य गुप्त्यै भद्रासनं भरतवन्दितम् आश्रयन्त्या। मध्ये अवधीर्णमिव माधवपादरक्षे मातस्त्वयापि मनुवंश महीपतीनाम्। राजासने रघुकुलोद्भव पादरक्षे नीराजनं समभवत् समयोचितं ते। श्लाकावशेन बहुश परिकूर्णिताभिः सामन्दमौळि मणिमङ्गलदीपिकाभिः। पृथ्वीपतीनां युगवत्किरीटा प्रत्यर्तिनां प्राणितुम् अर्तिनां च। प्रापुस्तदा राघवपादरक्षे त्वदीयम् आस्तानिगपादपीठम्।